द्वितीयम् एककं सार्थकं जीवितम्। अर्थपूर्णं भवेत् जीवितं। तदर्थं जीविते धार्मिकमूल्यानि परिपालनीयानि भवेयुः। एककेऽस्मिन् सौहार्दकुसुमानि सर्वे भवन्तु सुखिनः अभयदा माता इति त्रयः पाठाः सन्ति। चतुर्थः पाठः सौहार्दकुसुमानि। सत्यमेव जयते, यतो धर्मस्ततो जयः। एतादृशानि ध्येयवाक्यानि श्रुतानि किम्? श्रुतानि ध्येयवाक्यानि वदतु। द्वे ध्येयवाक्ये अत्र दत्ते। मानवजीवने ध्येयवाक्यानि आप्तवाक्यानि सुभाषितानि च नितरां प्राधान्यमर्हन्ति। मूल्याधिष्ठितं भवति जीवितं। विद्यालयाः सर्वदा एकत्वस्य सौहृदस्य च प्रभवस्थानानि भवन्ति। स्नेहः, त्यागः, दया, मैत्री, परोपकारः, कारुण्यम् इत्यादीनि विविधानि मानविकमूल्यानि अध्ययनेन समार्जनीयानि। कानिचन सुभाषितानि पठामः। परोक्षे कार्यहन्तारं प्रत्यक्षे प्रियवादिनं वर्जयेत् तादृशं मित्रं विषकुम्भं पयोमुखम्। अन्वयः। परोक्षे कार्यहन्तारं प्रत्यक्षे प्रियवादिनं च यत् मित्रं तादृशं मित्रं पयोमुखं विषकुम्भम् इव वर्जयेत्। आशयः। कानिचन मित्राणि अस्माकं पुरतः प्रियं वदन्ति, किन्तु ते अस्माकम् असान्निध्ये कार्यविघ्नं कुर्वन्ति। उपरिभागे क्षीरयुक्तम् अन्तः विषपूर्णं च घटं यथा वर्ज्यं तथा तादृशं मित्रं वर्जयेत्। विग्रहः। कार्यहन्तारं कार्यं हन्ति इति कार्यहन्ता तं। प्रियवादिनं प्रियं वदति इति प्रियवादी तं।